ओम सर्वेभ्यः श्रोतृभ्यः नमः। मुनित्रयं नमस्कृत्य लोकैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। गतपाठे अस्माभिः किं किं पठितं तदेकवारं स्मरामः। द्वन्द्वसमासप्रकरणे वयं भवामः। दशमः पाठः गतपाठः आसीत्। तत्र सूत्रं पठितम् अस्माभिः, शूद्राणाम् अनिरवसितानाम् इति। तस्मिन् सूत्रे तक्षायस्कारम् इति उदाहरणं दृष्टम्। एकवदभावविधायकम् इदं सूत्रं पठितम्। ततः परम् गवाश्वप्रभृतीनि च इति गवाश्वप्रभृतिगणे पठितानां शब्दानामपि विशिष्टा व्यवस्था ज्ञाता। तानि यथोच्चारितानि एव साधूनि भवन्ति इति। गवाश्वं, दासिदासम् इत्यादीनि उदाहरणानि दृष्टानि। ततः परम् अस्माभिः सूत्रम् आरब्धं वर्तते। विभाषा वृक्षमृगतृणधान्यव्यञ्जनपशुशकुन्यश्वबडपूर्वापराधरोत्तराणाम् इति। अतः तत्र विचारः प्रचलति। तस्य सूत्रार्थः दृष्टः। वार्तिकमपि एकं पठितं। वृक्षादौ विशेषाणामेव ग्रहणम् इति। तत्र व्याख्यातुः कस्याश्चित् पंक्तेः परिष्कारचर्चा मया कृता आसीत्। नाम अस्यां पंक्तौ परिष्कारस्य अपेक्षा वर्तते इति। सूत्रार्थः आदौ दृष्टः अस्माभिः। वृक्षादीनां सप्तानां द्वन्द्वः भवति। ततः अग्रे अश्व वडवेत्यादि द्वन्द्वत्रयञ्च प्राग्वत्वा इति। नाम वृक्षादिसप्तानां यः द्वन्द्वः अत्र पठितः वर्तते। नाम वृक्षश्च, मृगश्च, तृणञ्च, धान्यञ्च, व्यञ्जनञ्च, पशुश्च, शकुनिश्च इति एते सप्त। अपि च अश्ववडवेत्यादि द्वन्द्वत्रयमपि वर्तते। सप्तानां शब्दानाम् एकः द्वन्द्वः वर्तते सूत्रे। पुनः द्वन्द्वत्रयं पृथक् पृथक् वर्तते। अश्ववडव, पूर्वापर, अधरोत्तर, एतद् द्वन्द्वत्रयम् अन्यदपि वर्तते। अतः प्रकृते तत्र प्राग्वत्वा नाम पूर्ववत् समासः भवति, एकवद्भावः भवति, परन्तु विकल्पेन भवति इति पठितं। तत्र वार्तिकं वृक्षादौ विशेषाणामेव ग्रहणम् इति। तत्र व्याख्यात्रा कतिपये केचन एव चत्वारः एव परिगणिताः। वृक्षविशेषाणां, तृणविशेषाणां, धान्यविशेषाणां च इति, पशुविशेषाणां च इत्यर्थः इति तेन परिगणितं। परन्तु सर्वेपि एते सप्त अपि परिगणनीयाः। के वृक्षादयः ये वर्तन्ते सप्त। कुतः? तत्र मया अस्याः पङ्क्तेः परिष्कारं कुर्वता गतपाठे उक्तमासीत्। नागेशस्य पङ्क्तिः तत्र मया उक्ता आसीत्। सः वदति आदिना नाम अस्मिन् वार्तिके, नाम वृक्षादौ विशेषाणामेव ग्रहणमित्यस्मिन् वार्तिके आदिना मृगादिषट्कं गृह्यते। तर्हि वृक्ष प्लस् मृगादिषट्कं कति भवन्ति? सप्त भवन्ति। अतः कः नाम वृक्षविशेष तत्र व्याख्यात्रा यदुक्तं वृक्षविशेषवाचिनाम् इत्यत्र तत्र सर्वेषामपि ग्रहणं कर्तव्यम्। वृक्षविशेषवाचिनां, मृगविशेषवाचिनां, तृणविशेषवाचिनां, धान्यविशेषवाचिनां, व्यञ्जनविशेषवाचिनां, पशुविशेषवाचिनां, शकुनिविशेषवाचिनां च एवं रीत्या वक्तव्यम्। एव अत्र ग्रहणं भवति इति। समीचीनम्। अस्तु। ततः व्याख्यायाम् अयं विचारः स्वं रूपं
इति सूत्रे भाष्यवार्तिकयोः तथोक्तत्वादिति भावः तथा च वृक्षाश्च धवाश्च इत्यादुनायं विधिरिति फलितम् किन्तु जातिरप्राणिनाम् इति नित्यम् एकत्वम् एतावत् पर्यन्तम् अस्माभिः गते पाठे विचारः कृतः आसीत्। अस्तु, उदाहरणानि तु सन्ति अवशिष्टानि द्रष्टुम्। इदानीम् इतः परमस्माभिः उदाहरणानि द्रक्ष्यन्ते। कथयति व्याख्यातारं पश्यन्तु। तत्र वृक्षाद्यवयवकद्वन्द्वेषु वृक्षादि अवयवकद्वन्द्वेषु सप्तसु वृक्षद्वन्द्वम् उदाहरति इति। तत्र वृक्षाद्यवयवकद्वन्द्वाः ये वर्तन्ते, नाम येषां द्वन्द्वानाम् उपरि पठिताः वृक्षादयः सप्तशब्दाः अवयवभूताः भवन्ति, तेषां द्वन्द्वानां मध्ये वृक्षद्वन्द्वस्य उदाहरणम् अधुना कथयति इत्यर्थः। समीचीनम्। वृक्षविशेषाणामेव ग्रहणं भवति इत्यपि बुद्धौ स्थापनीयम्। सः विषयः अस्माभिः पूर्वमेव स्पष्टीकृतः वर्तते। समीचीनम्। अतः वृक्ष इति तस्य स्वस्य स्वरूपस्य ग्रहणं न भवति, परन्तु वृक्षवाचकः यः शब्दः वर्तते तस्य अत्र समासाय द्वन्द्वाय ग्रहणं भवति इत्यर्थः। अस्तु, उदाहरणं पश्यन्तु। कथयति प्लक्षेति। मूले उदाहरणं दत्तं किम्? प्लक्षन्यग्रोधम् इति दत्तमस्ति उदाहरणम्। तत्र प्लक्षः कश्चन वृक्षविशेषः, न्यग्रोधः सोऽपि कश्चन वृक्षविशेषः। न्यग्रोधस्य नामान्तरं वटः इति भवति, वटवृक्षम् इति वदामः खलु। प्लक्षस्य नामान्तरं तु द्रष्टव्यम्। तत्र कथयति, विग्रहं प्रदर्शयति। प्लक्षाश्च न्यग्रोधाश्च इति विग्रहः, एष विग्रहः प्रदर्श्यते। प्लक्षाश्च न्यग्रोधाश्च इत्यस्मिन् विग्रहे अलौकिकविग्रहः प्लक्षजस् न्यग्रोधजस् च अर्थे द्वन्द्वः इत्यनेन समासः प्रातिपदिकसंज्ञा सुबुलुक्। प्लक्षन्यग्रोधः इति तत्र विभाषा वृक्षं मृगतृणधान्य व्यंजन पशुशुकुन्यश्वबडवपूर्वावराधरोत्तराणाम् इत्यनेन सूत्रेण एकवद्भावः। समीचीनम्। अतः किञ्च समाहारद्वन्द्वः अपि अस्ति। समाहारद्वन्द्वः एतेन सूत्रेण न क्रियते। समाहारद्वन्द्वस्तु चार्थे द्वन्द्वः इत्यनेन, एतेन तु एकवद्भावः क्रियते। अतः प्लक्षन्यग्रोधम् सु आगच्छति, अम् पूर्वरूपादिकं कृत्वा प्लक्षन्यग्रोधम् इति रूपं सिद्ध्यति। विकल्पेन एष एकवद्भावः इति कृत्वा पक्षे प्लक्षन्यग्रोधाः इत्यपि तत्र उदाहरणं भवति इतरेतरयोगद्वन्द्वपक्षे। समीचीनम्। तत्र विकल्पसामर्थ्यात् इतरेतरयोगद्वन्द्वः अपि पक्षे उत्पन्नः। यद्यपि पूर्वं सिद्धान्तः कः कृतः वर्तते, द्वन्द्वश्च प्राणितूर्सेनाङ्गानाम् इत्यत्र कः सिद्धान्तः उक्तः आसीत्? समाहारस्य एकत्वादेव एकत्वे सिद्धे नियमार्थम् इदं प्रकरणम्। सः नियमः तत्रैव यत्र नित्यतया विधीयमानं वर्तते पूर्वं। कः नियमः? नाम येषां समाहारद्वन्द्वः एव भवति। प्रकृते तु विकल्पेन एकवद्भावः विहितः। अतः पक्षे अपरस्मिन् पक्षे यत्र एकवद्भावः नास्ति तत्र इतरेतरयोगद्वन्द्वः सावकाशः अस्ति। तत्र इतरेतरयोगद्वन्द्वः एव भविष्यति यत्र एकवद्भावः न भविष्यति। अतः तत्र विकल्पसामर्थ्यात् प्लक्षन्यग्रोधाः इत्यपि प्रयोगः भवति। समीचीनम्। एवमेव सर्वत्र अग्रेपि प्रयोगः ज्ञातव्यः। अग्रे कथयति। व्याख्यातारं पश्यन्तु। मृगद्वन्द्वमुदाहरति इति। वृक्षाणां द्वन्द्वस्य तु दृष्टं, मृगद्वन्द्वमुदाहरति। अत्रापि वृक्षादौ विशेषाणामेव ग्रहणं। तत्र आदिशब्देन मृगाः अपि अन्तर्भवन्ति इति कृत्वा मृगेष्वपि
तत्र मृगशब्दस्य ग्रहणो न भविष्यति, परन्तु मृगवाचकाः ये अन्ये शब्दाः सन्ति तेषां ग्रहणं समासाय भविष्यति इति। तत्र उदाह्रियते किम्? रुरुपृषतमिति। तस्य विग्रहः दर्श्यते। रुरवश्च पृषताश्च इति। रुरु इति उकारान्तः शब्दः गुरुशब्दवत् रूपाणि, पृषताश्च इति अकारान्तः शब्दः रामवत् रूपाणि। समीचीनम्। तर्हि तत्र रुरुः इति कश्चन मृगविशेषः भवति। कश्चन मृगविशेषः, तस्य नाम इदम्। पृषतः इति कृष्णवर्णीयः मृगविशेषः भवति। तस्य एतेन व्यवहारः भवति अनेन शब्देन। समीचीनम्। तर्हि विशेषवाचकयोः अनयोः मृगशब्दस्य मृगार्थे प्रयुज्यमानयोः शब्दयोः तत्र समासः भवति। समासः प्राग्संज्ञा सुब्लुक् रुरुपृषत इति अवशिष्यते। सु अम् समाहारः एकवद्भावः वृक्ष विभाषा वृक्षमृग इत्यादिना रुरुपृषतम् इति सिद्ध्यति। पक्षे यत्र एकवद्भावः न भवति तत्र इतरेतरयोगद्वन्द्वः रुरुपृषदाः इत्यपि उदाहरणं भवति इत्यर्थः। समीचीनम्। अग्रे कथयति तृणद्वन्द्वमुदाहरति इति। तत्रापि यथा पूर्वमेव एकवद्भावः। तर्हि तृणद्वन्द्वे कथयति किमुदाहरति? कुशेति मूले द्रष्टव्यम्। कुशकाशम्। कुशकाशम् इत्यत्र पश्यन्तु। कुशाश्च काशाश्च सर्वत्र बहुवचने विग्रहः क्रियमाणः वर्तते। एतमपि विषयं बुद्धौ एकत्र स्थापयन्तु, अग्रे विषयः स्पष्टः भविष्यति। समीचीनम्। तर्हि कुशाश्च काशाश्च इति विग्रहः क्रियते। पूर्वदेव समासः प्रातिपदिकसंज्ञा सुब्लुक् कुशकाश इति अवशिष्यते। तृणविशेषाः भवन्ति, तेषां कुशा इति शब्देन व्यवहारः भवति। एवमेव अन्या काचित् जातिः अथवा प्रजातिः तृणानां भवति, सा काश इति शब्देन व्यवह्रियते। अतः कुशाश्च काशाश्च इत्यत्र पूर्ववतैव विग्रहः एतद् अलौकिकविग्रहः समासः प्रातिपदिकसंज्ञा सुब्लुक् कुशाकाश इति। कुशाश्च काशाश्च कुशशब्दः तत्र अकारान्तः पुल्लिङ्गे एव स्वीक्रियते। स्त्रीलिङ्गे अपि अस्ति, पुल्लिङ्गे अपि अस्ति। एवं तर्हि कुशकाशम् इति प्रयोगः भवति एकवद्भावपक्षे, अपरत्र तु इतरेतरयोगद्वन्द्वः भवति, एकवद्भावः च न भवति। कुशकाशाः इति तत्र रूपद्वयं लभ्यते। समीचीनम्। वृक्ष मृग तृण एतद्वाचकानाम् अस्माभिः उदाहरणानि दृष्टानि। अग्रे सूत्रे वर्तते धान्यशब्दः। इदानीं धान्यवाचकानां शब्दानां विकल्पेन एकवद्भावं पश्यामः। कथयति धान्यद्वन्द्वमुदाहरति। धान्यद्वन्द्वस्य किम् उदाहरणं दत्तं? व्रीहीति। मूले पश्यन्तु व्रीहियवम् व्रीहियवाः। व्रीहयश्च यवाश्च इति विग्रहः इत्युक्तम्। मूले विग्रहः एवं रीत्या उक्तः। तर्हि तत्र प्रकृते अपि व्रीहि शब्दः तादृशः वर्तते यः धान्यविशेषवाचकः वर्तते। अपि च यव अपि धान्यस्य एव प्रजातिविशेषः कश्चन जातिविशेषः कश्चन वर्तते, भेदविशेषः कश्चन वर्तते। अतः धान्यवाचिनोः अनयोः उभयोः एकवद्भावपक्षे व्रीहियवम् इति भवति, इतरेतरयोगद्वन्द्वपक्षे व्रीहियवाः इति भवति। कुतः? यतः एकवद्भावः अनेन सूत्रेण विकल्पेन क्रियते इत्यतः। अग्रे कथयति व्यञ्जनद्वन्द्वमुदाहरति। व्यञ्जनशब्दः खलु वर्तते सूत्रे।
वृक्ष मृग तृण धान्य व्यंजन पंचमः शब्दः। किम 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 उदाहरणं दत्तं? दधि घृतम्। दधि एकं व्यंजनं भवति, घृतमपि एकं व्यंजनं भवति। अतः उभयोः व्यंजनवाचिनोः प्रकृते समासः भवति। दधि च घृतं च। अत्र एकवचने विग्रहः कृतः अस्ति। अत्रापि किञ्चित् बुद्धिं कुर्वन्तु। क्वचित् बहुवचने विग्रहः दर्शितः पूर्वं व्याख्यातरा, क्वचित् एकवचने अस्ति दर्श्यमानः। तस्मिन् विषये अपि अस्माभिः विशिष्टा व्यवस्था अचिरेण एव ज्ञास्यते, द्रष्टव्यम्। अत्र बहुत्वेन अपि विग्रहः भवितुमर्हति, एकत्वेन एव भवितुमर्हति, एकत्वेन अपि भवितुमर्हति। परन्तु पूर्वं बहुत्वेन एव विग्रहः कुतः प्रदर्शिताः तद्विषये अग्रे इतोपि अस्माकं काचित् स्पष्टता भविष्यति। भवतु। घृतं च दधि च घृतं च इति विग्रहः दर्श्यते। तयोः समाहारः दधिघृतम् इति। यत्र तु समाहारद्वन्द्वः नास्ति तत्र तु दधिघृते इति इतरेतरयोगद्वन्द्वे समस्तपदं लप्स्यते। अग्रिमः शब्दः कः अस्ति सूत्रे? षष्ठः शब्दः इति चेत् पशु। तर्हि अग्रे कथयति व्याख्याता पशुद्वन्द्वमुदाहरति। इदानीं पशुवाचकानां शब्दानां द्वन्द्वे एकवद्भावव्यवस्थाम् उदाहरति, नाम एकवद्भावयुक्तम् उदाहरणं कथयति। किं? गोमहिषमिति। कथं तस्य विग्रहः? पश्यन्तु। गावश्च महिषाश्च इति विग्रहः क्रियते। तर्हि गावश्च महिषाश्च इत्यवस्थायां गोजस् महिष जस् अन्यत् कार्यं पूर्ववत् गोमहिष इति एकवद्भावपक्षे नपुंसकत्वं समाहारत्वम् एकत्वं सुप्रत्ययः अम् पूर्वरूपं गोमहिषम्। यत्र तावत् यस्मिन् पक्षे एकवद्भावः न भवति, विकल्पस्य एकस्मिन् पक्षे, तत्र गोमहिषाः इति प्रयोगः भवति। समीचीनम्। अग्रे कथयति शकुनि द्वन्द्वमुदाहरति। अग्रिमः शब्दः वर्तते शकुनि इति, सप्तमः शब्दः। मृगादौ वृक्षादौ अन्तिमः शब्दः। वृक्षादि सप्तसु अन्तिमः शब्दः शकुनि। शकुनि नाम पक्षी इति मया ह्यः अपि उक्तम्। किमुदाह्रियते? शुकबकम् शुकबकाः। शुकाश्च बकाश्च इति विग्रहः एवं खलु। तत्र शुकः कश्चन पक्षीविशेषः, बकः अयमपि कश्चन पक्षीविशेषः। अतः तत्र समासः भवति, विकल्पेन भवति। अतः तत्र एकवद्भावपक्षे समासः विकल्पेन न भवति, एकवद्विकल्पेन भवति इति मया वक्तव्यम्। अतः एकवद्भावपक्षे शुकबकम् इति प्रयोगः, इतरेतरयोगद्वन्द्वपक्षे तु शुकबकाः इत्येव उदाहरणं भवति इत्यर्थः। समीचीनम्। अग्रे कथयति। तर्हि एतावता वृक्षात् सप्तानाम् उदाहरणानि अस्माभिः दृष्टानि। अग्रे कथयति अश्ववडवादिद्वन्द्वमुदाहरति। द्वन्द्वत्रयम् अतिरिक्तं वर्तते। तत्र प्रथमम् उदाहरति अश्ववडवम् इति। कथयति अश्वाश्च वडवाश्च इति विग्रहः। समीचीनम्। समासः प्रातिपदिकसंज्ञा सुब्लुक् अश्ववडव इति आयाति। तत्र वडव शब्दः स्त्रीलिङ्गे एव किल। तर्हि अश्वाश्च वडवाश्च सत्यं स्त्रीलिङ्गे एव वर्तते। समाहारे नपुंसकत्वं भविष्यति। नपुंसकत्वात् ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन वडवा इत्यत्र विद्यमानस्य आकारस्य अ इति भविष्यति। अतः अश्ववडव सु अम् अश्ववडवम् इति भवति।
विकल्पेन खलु एषा व्यवस्था अतः पक्षे अश्ववडवौ इत्यपि भवति। व्याख्याता कथयति पूर्ववदश्ववडवौ इति। अश्ववडवौ इत्यत्र पूर्वपदवत् पुल्लिङ्गता, पूर्वपदवत् तत्र पुल्लिङ्गता भवति इत्यर्थः। समीचीनम्। पूर्ववदश्ववडवौ इति अस्माभिः इति सूत्रम् अस्माभिः गतप्रकरणेषु पठितम्। पूर्ववदश्ववडौ तेन सूत्रेण किमुच्यते स्म चेत् नाम अश्ववडयोः विभाषा एकपदभावः उक्तः। तत्र एकपदभावात् अन्यत्र परवल्लिङ्गतायां प्राप्तायाम् इदमारभ्यते अश्ववडवयोः नाम पूर्ववल्लिङ्गं भवति इति। पूर्ववदश्ववडौ इति लिङ्गविधायकं सूत्रम् अस्माभिः तत्र तत्पुरुषप्रकरणे पठितमासीत्। लिङ्गचर्चा तत्र जायमाना आसीत् इति कृत्वा समासचर्चा तु अत्र क्रियमाणा वर्तते। समीचीनम्। अतः कथयति पूर्ववदश्ववडवौ इति अश्ववडवौ इत्यत्र पूर्वपदवत् पुल्लिङ्गता नाम अश्वशब्दस्य यथा लिङ्गं वर्तते तद्वदेव अत्र समग्रस्य पदस्यापि लिङ्गविधानम् अस्माभिः ज्ञातव्यम् इत्यर्थः। समीचीनम्। अग्रिमः द्वन्द्वः अपि तत्र कश्चन वर्तते। प्रथमः द्वन्द्वः तु अयम् अश्ववडवौ। द्वितीयः द्वन्द्वः उदाहरणे कः वर्तते पूर्वापरम्। पूर्वापर इति इत्याख्यः द्वन्द्वः पठितः खलु। अतः तस्यापि रूपाणि व्याख्यात्रा न चर्चितानि अस्माभिः चर्चनीयानि। मूले तु दत्तानि सन्ति। किमुक्तम् पूर्वापरम् कथं विग्रहः चेत् पूर्वे च अपरे च सर्वनामसंज्ञा भवति खलु। पूर्व अपि च अपर अनयोः। अतः पूर्वे च अपरे च एवं रीत्या तत्र विग्रहः अस्माभिः ज्ञातव्यः। समीचीनम्। ततः प्रकृते एकवद्भावपक्षे पूर्वापरम् इति प्रयोगः भवति। विकल्पेन खलु एकवद्भावः उक्तः। अतः यस्मिन् पक्षे एकवद्भावः न भवति तत्र तु पूर्वापरे इति इतरेतरयोगद्वन्द्वः भवति। एकवद्भावश्च न भवति इति। एवमेव अन्तिमं तृतीयं युगलं किं वर्तते अथवा तृतीयः द्वन्द्वः कः पठितः सूत्रे चेत् अधरोत्तराणाम् एवं खलु तत्र पदं श्रूयते। तर्हि अधरोत्तर इत्यत्र तस्य विग्रहः कथम् इति चेत् तत्रापि विग्रहः एवमेव अधरे च उत्तरे च। यतः अधर उत्तर अनयोः उभयोः अपि शब्दयोः तत्र सर्वनामसंज्ञा भवति इति कृत्वा अतः अधरे च उत्तरे च इत्यत्रापि द्वन्द्वे सति तत्र एतेन एकवद्भावे सति अधरोत्तरम् इति प्रयोगः भवति। विकल्पेन एकवद्भावः विहितः। अतः पक्षे इतरेतरयोगद्वन्द्वोऽपि भवति। अधरोत्तरे एकवद्भावाभावे इत्यपि प्रयोगः भवति। इति एतावत्पर्यन्तम् इमानि उदाहरणानि उदाहृतानि। उदाहरणानि सर्वाणि अपि क्रमेण अत्र प्रदत्तानि। क्व मूले इदानीम् एतत् सूत्रसम्बद्धम् अथवा एतत् सूत्रसम्बद्धविशिष्टनियमविधायकं वार्तिकम् अग्रे पठ्यते। समीचीनम्। तद् वार्तिकं तस्य वार्तिकस्य इंगितं करोति व्याख्याता फलसेनेति। मूले द्रष्टव्यं वार्तिकं। फलसेना वनस्पति मृगशकुनि क्षुद्रजन्तु धान्यतृणानां बहुप्रकृतिरेव द्वन्द्वः एकवद्भवतीति वाच्यम्। वार्तिकस्य पदच्छेदः द्रष्टव्यः। फलसेना वनस्पति मृगशकुनि क्षुद्रजन्तु धान्यतृणानाम् इति एकं पदं प्रथमाविभक्तेः षष्ठीविभक्तेः बहुवचनान्तम्।
फलञ्च सेना च वनस्पतिश्च मृगश्च शकुनिश्च क्षुद्रश्च जन्तुश्च धान्यञ्च तृणानि च फलसेना वनस्पति मृग शकुनि क्षुद्र जंतु धान्य तृणानि तेषाम् फलसेना वनस्पति मृग शकुनि क्षुद्र जंतु धान्य तृणानाम् बहुप्रकृतिः द्वितीयं पदं बहुप्रकृतिः प्रथमा विभक्तेः एकवचने अस्ति पुंलिङ्गे च अस्ति कुतः यतः द्वन्द्वः इत्यस्य विशेषणम् अस्ति प्रकृतिशब्दः स्त्रीलिङ्गे परन्तु बहुव्रीहि समासापन्नः प्रकृतिशब्दः विशेष्यानुसारं लिङ्गं गृह्णाति अतः अत्रापि बहुव्रीहि वर्तते क्व बहुप्रकृतिः इत्यत्र बह्व्यः प्रकृतयः सन्ति यस्य सः बहुप्रकृतिः कः द्वन्द्वः तर्हि बह्व्यः बह्वी इत्यस्य पुंवद्भावः भवति स्त्रियाः पुंवद्भावं समानाधिकरणे स्त्रियां पूर्णे प्रियादिषु इत्यनेन अतः बहु इत्येवं श्रूयते अतः बहुप्रकृतिः इति लभ्यते एव इति अव्ययपदम् ततः द्वन्द्वः इति प्रथमान्तम् एकवत् इति प्रथमा इति अव्ययम् इति इत्यपि अव्ययम् वाच्यम् इति प्रथमान्तम् विधीयमानम् वार्तिकस्य अर्थः ज्ञातव्यः अस्ति ज्ञास्यते पदच्छेदः दृष्टः विग्रहः अपि ज्ञातः अतः अधुना अर्थस्य अवगमने क्लेशो न भविष्यति व्याख्याता किं कथयति एकवद्भाव प्रकरण शेषभूतमिदं वाक्यम् इदं वार्तिकं नाम इदं वार्तिकम् एकवद्भाव प्रकरणं यद् उक्तम् अस्ति एतावता कुतः आरभ्य द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यतः आरभ्य तत् प्रकरणशेषभूतम् इदं वार्तिकं भवति इति किं वार्तिकम् फलसेना वनस्पति इत्यादि वार्तिकम् समीचीनम् तत्र कथयति अग्रे द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यादि सूत्रैः ततः आरभ्य तावत्पर्यन्तम् अस्माभिः एकवद्विधायकानि यानि सूत्राणि पठितानि तैः सूत्रैः फलसेनादीनां द्वन्द्वे एकवचनं फलसेनादीनां नाम फलसेनादयः के ये अत्र वार्तिके पठिताः फलसेना वनस्पत्यादयः फलसेनादीनां द्वन्द्वः एकवद्भवन् एकवद्भावं प्राप्नुवन् बहुवचनान्तावयवकः एव एकवद्भवति अत्र अस्ति वार्तिकस्य समग्रोऽपि अर्थः अतः अवधानेन श्रोतव्यः पुनः उच्यते नाम द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यतः यः द्वन्द्वः एतावत्पर्यन्तम् अस्माभिः पठितः तैः सूत्रैः द्वन्द्वश्च प्राणितूर्यसेनाङ्गादिभिः सूत्रैः फलसेनादीनां द्वन्द्वः यदि क्रियमाणः भवति तर्हि सः द्वन्द्वः एकवद्भवन् नाम फलसेनादीनाम् एकवद्भावः तैः द्वन्द्वः न क्रियते एकवद्भावः क्रियते तर्हि फलसेनादीनां यः द्वन्द्वः वर्तते तस्य यः एकवद्भावः क्रियमाणः वर्तते तर्हि तादृशः द्वन्द्वः एकवद्भवन् बहुवचनान्तावयवकः एव एकवद्भवति इति नाम तस्य द्वन्द्वस्य अवयवाः ये सन्ति अवयवाः नाम प्रकृतयः याः वर्तन्ते ताः प्रकृतयः बहुवचनान्ताः एव स्युः इति नियमः क्रियते न एकत्व द्विवचनान्तावयवकः इत्यर्थः परन्तु एकत्व द्विवचनान्तावयवकः सह द्वन्द्वः न स्यात् अर्थात् लौकिक विग्रहवेलायाम् अलौकिक विग्रहवेलायां तत्र यः द्वन्द्वः अस्माभिः प्रस्तूयते तत्र श्रूयमाणानि पदानि बहुवचने एव स्युः अयमर्थः कुतः लभ्यते वार्तिके उक्तं खलु बहुप्रकृतिः सह द्वन्द्वः स्यात् तस्य बह्व्यः प्रकृतयः नाम किमुक्तम् एकवदनं बहुवचनान्तावयवकः सह द्वन्द्वः स्यात् इति खलु बह्व्यः प्रकृतयस्तु भवन्ति एव परन्तु तत्र बहुप्रकृति इत्यनेन किं विषयः कः अवशिष्टः कः विषयः विवक्षितः नाम बहुवचनान्तता तत्र बहुप्रकृति इत्यनेन अपेक्षिता वर्तते एवं खलु
नाम बहुवचनान्त प्रकृतिः। तत्र बह्व्यः प्रकृतिः यस्य सः इति मया विग्रहः प्रदर्शितः खलु। तथा विग्रहः न दर्शनीयः इति मे भाति। तत्र बहुवचनान्ताः प्रकृतयः सन्ति यस्य द्वन्द्वस्य, सः बहुप्रकृतिः द्वन्द्वः इति वक्तव्यम्। अथवा बह्व्यः प्रकृतयः इति तु न, यथा प्रकृतिद्वारा तु तत्र एकवचनमेव खलु गृह्यते। प्रकृति नैव, प्रकृतिद्वारा तु यस्मात् प्रत्ययः विधीयते सा खलु गृह्यते। अतः प्रकृते बहुप्रकृतिशब्दद्वारा तत्र बहुवचन प्रकृतिः ग्राह्या इति अभिप्रायः अस्ति। बहुप्रकृतिरेव द्वन्द्वः। यस्मिन् द्वन्द्वे बहुप्रकृतिः भवति, नाम तत्र वर्तिपदार्थाः ये वर्तन्ते ते बहुवचनान्ताः एव स्युः खलु। एकवचनान्तानि तानि पदानि अथवा बहुवचनान्तानि न स्युः। अतः अत्र किञ्चित् अवधानं कुर्वन्तु, अन्यथा एतेन पदेन तत्र भ्रमः जायते। बहुप्रकृतिः इति यदुक्तं द्वन्द्वः, द्वन्द्वे तु नाम तत्र न्यूनातिन्यूनं प्रकृतिद्वयं स्वीकुर्मः एव वयं द्वन्द्वं कर्तुं। कदा यदा अस्माभिः तत्र वस्तुतः प्रकृतिः न स्वीक्रियते, पदमेव स्वीक्रियते, पदयोः एव तत्र द्वन्द्वः भवति। पश्चात् वयं पदसम्पादकानां प्रत्ययानां लोपं कुर्मः, सुब्लुकं तत्र कुर्मः, सुब्लुकं कुर्मः। परन्तु प्रकृते बहुप्रकृति शब्देन भवन्तः मूलप्रकृतिं नावगच्छन्तु, परन्तु बहुवचनान्तताम् अवगच्छन्तु। एवं खलु। प्रकृतिशब्दः अत्र वचनशब्दे रूढः वर्तते इति एव अवगच्छन्तु। अतः एव एतादृशः अपेक्षितः अर्थः लभ्यते खलु। कः अर्थः? नाम द्वन्द्वश्च प्राणिसूर्यसेनाङ्गानाम् इत्यादिसूत्रैः फलसेनादीनां द्वन्द्वः एकवद्भवन् बहुवचनान्तावयवकः। बहुवचनान्ता प्रकृतिः यस्य सः बहुप्रकृतिः द्वन्द्वः इति वक्तव्यम्। तथा च वचनान्तः अपि यदि आनयः तर्हि तत्र वचनान्त बहुवचनान्ता, तत्र वचनान्ता इति पदस्य तत्र लोपः वा वक्तव्यः। स च लोपः तु चिन्तनीयः। कुतः? यतः बहुव्रीहौ अस्माभिः उत्तरपदलोपविधायकं तत्र वार्तिकद्वयं पठितं वर्तते। किम्? नयोस्त्यर्थानां वाच्यो वाचोत्तरपदलोपः इति। अत्र नयः प्रसङ्गः नास्ति। अथवा अन्यद्वार्तिकं तत्र पठितं प्रादिभ्यो धातुजस्य वाच्यो वाचोत्तरपदलोपः, सापि अत्र व्यवस्था नास्ति। अपि च सप्तम्युपमानपूर्वपदस्योत्तरपदलोपश्च सापि अत्र व्यवस्था नास्ति। अतः एषः यः अर्थः अत्र उच्यमानः वर्तते, नाम एकवद्भवन् बहुवचनान्तावयवकः एकवद्भवति इति। अयमर्थः कुतः उच्यमानः वर्तते? बहुप्रकृतिरेव द्वन्द्वः। तत्र बहुप्रकृतिः इत्यनेन शब्देन इत्यस्मात् शब्दात् सः अर्थः अस्माभिः ज्ञायमानः वर्तते। परन्तु तादृश अर्थकरणे बहुप्रकृतिः इत्यत्र समासः कः वक्तव्यः? बहुवचनान्त प्रकृतिः इति यदि कथयामः तर्हि तो द्वन्द्वस्य विशेषणं न स्यात् खलु। अतः बहुव्रीहि एव वक्तव्यं। तर्हि बहवः प्रकृत्यः यस्य द्वन्द्वस्य इति वा, अथवा बहुवचनान्त प्रकृतिः यस्य द्वन्द्वस्य इति वा विग्रहं कृत्वा तत्र अस्माभिः बहुशब्देन बहुवचनमेव तत्र ग्राह्यम्।
बहुशब्देन वचन विशेष बहुवचनत्वमेव ग्राह्यम्। अतः अस्य प्रयोगस्य एवं तत्र अर्थः अवगन्तव्यः। यद्यपि अस्य बहुव्रीहौ कश्चन मम सन्देहः अस्ति, नाम वचनशब्दः यदि तत्र वचनशब्दस्य अर्थः यदि ग्राह्यः तर्हि तत्र बहुव्रीहैः कथं निर्वाह्यः इति अस्ति। भवतु वार्तिकस्य यः अर्थः अस्ति सः तु स्फुटः अस्ति एव, व्याख्यादिकं दृष्ट्वा ज्ञायते एव। अपि च अग्रे याः सिद्धान्तः अथवा यानि उदाहरणानि अवलोकयिष्यन्ते तेषाम् उदाहरणानां साधनाय प्रकृते अथवा सिद्धान्तकथनाय प्रकृते बहुप्रकृतिः इत्यत्र तत्र बहुवचनान्तता एव ग्राह्या। नाम तत्र बहुव्रीहि समासमादाय तादृशः द्वन्द्वः यस्य प्रकृतयः बहुवचनान्ताः स्युः इत्येव तत्र अर्थः वस्तुतः अपेक्षितः वर्तते। अतः तादृशस्थले तस्य द्वन्द्वस्य एकवद्भावः भवति। यदि तस्य द्वन्द्वस्य प्रकृतयः बहुवचनान्ताः न सन्ति, एकवचनान्ताः वर्तन्ते अथवा द्विवचनान्ताः वर्तन्ते, तर्हि तत्र सः समासः न भवति इति। न एकवद्भावः न भवति, समासस्तु भविष्यति, एकवद्भावः न भवति इति। परन्तु केषां केषां शब्दानां सन्दर्भे तत्र नियमनं कृतं, ये शब्दाः अत्र वार्तिके परिगणिताः, अतः तत्र अवधानं कृतं। फल, सेना, वनस्पति, मृग, शकुनि, क्षुद्र, जन्तु, धान्य, तृण, एते आहत्य 9 सन्ति। कति सन्ति? 9 सन्ति। अतः एते 9 शब्दाः, एतेषु यदि एकवद्भावः उच्यमानः वर्तते द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यतः आरभ्य सूत्रैः, तर्हि सः एकवद्भावः तदा एव भविष्यति यदा द्वन्द्वे बहुवचनत्वेन विग्रहः प्रदर्शितः वर्तते। यदि एकवचनत्वेन अथवा द्विवचनत्वेन विग्रहः प्रदर्श्यते तर्हि एकवद्भावः न भविष्यति। तर्हि पक्षे इतरेतरयोगस्थानि अपि उदाहरणानि लप्स्यन्ते इत्यर्थः। अस्तु, भवतु। मम तु अत्र बहुप्रकृतिः इति प्रयोगविषये संशयः वर्तते। नाम बहुवचनान्ता प्रकृतिः यस्य द्वन्द्वस्य इत्येवं रीत्या तत्र अर्थनिर्वाहः बहुप्रकृति इत्यनेनैव कथं जायते, तत्र वचनान्तशब्दः कुत्र गतः, कथं लब्धः, लब्धश्चेत् तर्हि सः समासे बहुप्रकृति इत्यत्र समासे किमर्थं न श्रूयमाणः वर्तते, तत्र वचनान्त इत्यस्य लोपव्यवस्था का, अथवा तत्र बहु इत्यनेन वचनम् इत्येव अर्थः यदि गृह्यते, नाम बहुवचनम् इत्येव बहु इत्यनेन अर्थः गृह्यते, तर्हि बहुः प्रकृतिः यस्य एवम् अर्थः भविष्यति। तथा चेत् प्रकृतिः तु सा भवति यस्याः प्रत्ययः विधीयते, न वा? तर्हि प्रकृतेः विशेषणं बहुशब्दः भविष्यति। तर्हि बह्व्यः प्रकृतयः यस्य इति अर्थः भविष्यति। सः तु अर्थः नापेक्षितः। यथा मया भ्रमवशात् इदानीमेव आरम्भे यः अर्थः उक्तः, सः तु अर्थः अत्र नापेक्षितः। अतः प्रयोगः एषः चिन्तनीयः इति मे भाति। तथापि विशेषः यदि स्फुरेत मम, तर्हि अहं कथयेयं निश्चयेन, पश्चादपि कथयेयं। परन्तु सद्यः तु अत्र भवन्तः एवमेव अर्थं स्वीकुर्वन्तु। बहुवचनान्ता प्रकृतिः यस्य द्वन्द्वस्य सः द्वन्द्वः बहुप्रकृतिकः अथवा बहुप्रकृतिः सः द्वन्द्वः इति। अतः अस्तु, तर्हि शब्दाः परिगणिताः, 9 विधाः शब्दाः अस्माकं पुरतः वर्तन्ते। तेषां नवानां शब्दानाम् अस्माभिः यदि द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यतः आरभ्य उक्तैः सूत्रैः अथवा उक्तेषु सूत्रेषु केनचित् सूत्रेण यथा यथं यद्यत् सूत्रं प्राप्यमाणं वर्तते एतेषां शब्दानां द्वन्द्वपक्षे एकवद्भावाय, तर्हि तत्रैव विग्रह, नाम एतेषां शब्दानां तत्रैव एकवद्भावः विधातव्यः यदि विग्रहवेलायां बहुवचनान्तता अस्माभिः विवक्षिता भवति अथवा बहुवचनान्तता तत्र श्रूयमाणा भवति, अन्यथा तु न। समीचीनम्। एवं तर्हि अग्रे कथयति, न तु एकवचन द्विवचनान्तावयवकः इत्यर्थः। विषयः स्पष्टः उक्तः अस्ति, एतावता तदेव चर्चितम् अस्माभिः।
अग्रे कथयति तत्र फलद्वन्द्वम् उदाहरति। इदं वार्तिकम्, इदं स्मरन्तु, इदं वार्तिकम् एकवद्भावस्य विधायकं नास्ति, परन्तु एकवद्भावपक्षे नियामकं वर्तते। अतः एव वार्तिकस्य व्याख्यानारम्भसमये व्याख्यात्रा उक्तं, किमुक्तम्? एकवद्भावप्रकरणशेषभूतमिदं वार्तिकम् इति। नाम तत्र कश्चन नियमः एतेन वार्तिकेन उक्तः। नाम इतः पूर्वं पठितैः सूत्रैः एकवद्भावः यदि वक्तव्यः तर्हि एतेषां शब्दानां यदि एकवद्भावः वक्तव्यः तर्हि तत्र तेषां प्रकृतयः तस्य द्वन्द्वस्य प्रकृतयः, नाम एतत् शब्दयुक्तस्य एते नवशब्दाः ये पठिताः सन्ति, एतेषां शब्दानां द्वन्द्वे शब्दानां यः द्वन्द्वः वर्तते तस्य द्वन्द्वस्य प्रकृतिः बहुवचनान्ता एव भवेत्। समीचीनम्। तत्र फलद्वन्द्वम् उदाहरति। पश्यामः, फलशब्दं यद्यपि विभाषा वृक्ष मृगतृणधान्य इत्यत्र फलशब्दः नागतः, परन्तु कथं तत्र समासः केन भवितुमर्हति चेत् सः विषयः अस्माभिः पूर्वं पठितः अस्ति, अत्र पुनः चर्चयिष्यते। जातिरप्राणिनाम् इत्यत्र भवतु। किमुदाहरति? बदराणि चामलकानि च बदरामलकम् इति कथयति। वार्तिके फलशब्दः परिगणितः। बदरी फलानि आमलकी फलानि च इत्यर्थः। तत्र कथं फलार्थः स्वीक्रियते इति अस्माभिः जातिरप्राणिनाम् इत्यत्रापि जातिव्यक्तिपक्षं चर्चयद्भिः तत्रापि अस्माभिः स्फुटीकृतः विचारः अत्रापि क्रियते। किम्? विकारतद्धितस्य फले लुक्, विकारतद्धितप्रत्ययः आयाति बदर्याः फलमित्यस्मिन् अर्थे, परन्तु फले लुक् इत्यनेन सूत्रेण तस्य लुक् भवति। लुक् तद्धित लुकि इत्यनेन स्त्री प्रत्ययस्यापि लुक् भवति। अतः बदर इति शब्दः एव अवशिष्यते। अतः बदर्याः फलानि बदराणि इति भवति। समीचीनम्। तर्हि का स्थितिः अवशिष्यते? सर्वं सुब्लुक् इत्यादिकं कृत्वा बदर आमलक, बदरामलक इति सिद्ध्यति, इति आयाति। तत्र कथयति जातिरिति मूले कथयति जातिरप्राणिनाम् इति एकवद्भावः। कथयति बहुवचनान्तावयवकद्वन्द्वात् जातिरप्राणिनाम् इति एकत्वम् इत्यर्थः। समीचीनम्। एकत्वं तेन एव केन जातिरप्राणिनाम् इति, परन्तु एतेन वार्तिकेन कः नियमः कृतः? नाम तस्य द्वन्द्वस्य ये शब्दाः अत्र पठिताः सन्ति ते यस्मिन् द्वन्द्वे भवन्ति तस्य द्वन्द्वस्य प्रकृतयः याः वर्तन्ते ताः बहुवचनान्ताः एव स्युः इति। तर्हि अस्माभिः अत्र बहुवचनत्वेनैव खलु विग्रहः कृतः। कथं? बदराणि चामलकानि च इति। समीचीनम्। अतः एवं रीत्यापि पूर्वं कृतस्य प्रकृतिभाव एकवद्भावस्य विषये अस्माभिः एतद्वार्तिकं पुरस्कृत्य एव अवधानं कर्तव्यम्। समीचीनम्। अग्रे कथयति बहुप्रकृतिरेव इत्यस्य प्रयोजनमाह। बहुप्रकृतिरेव द्वन्द्वः एकवद्भवति इति। समीचीनम्। अग्रे कथयति नाम बहुप्रकृतिः इति कुतः उक्तम्? तत्तु पूर्वमपि उक्तमेव। किं नाम यदि तत्र प्रकृतेः एकवचनान्तता वर्तते अथवा विग्रहे विद्यमानानि पदानि एकवचने अथवा द्विवचने भवन्ति तदा तत्र एकवद्भावः न भवति। अतः कथयति किं? नेहेति। मूले कथयति नेह अर्थात् अत्र न क्व न बदरामलके। तत्र विग्रहः कथं क्रियते? बदरञ्चामलकञ्च इति विग्रहः क्रियते।
तर्हि तत्र तु एकवद्भावः न भवति, अपि तु इतरेतरयोगद्वन्द्वः एव भवति। कुतः? फलसेना वनस्पति इत्यादि वार्तिकनियमात्। अतः अग्रे कथयति बहुवचनान्तावयवकद्वन्द्वत्वाभावात् न जाति प्राणिनामिति एकत्वम्। प्रकृते अस्य द्वन्द्वस्य अवयवाः ये वर्तन्ते ते बहुवचनत्वं न भजन्ते, बहुवचनत्वं तेषां नास्ति इति कृत्वा प्रकृते एकवद्भावोऽपि न भवति इत्यर्थः। समीचीनम्। एवम् अग्रिमम् उदाहरणं ददाति। रथिकाश्वारोहौ कथं विग्रहः? रथिकश्च अश्वारोहश्च। अत्रापि पश्यन्तु, अस्य द्वन्द्वस्य यानि पदानि वर्तन्ते तानि पदानि बहुवचने न सन्ति, एकवचने सन्ति। एकवचने सन्ति इति कृत्वा प्रकृते एकवद्भावः अपि न भवति, अपि तु तत्र इतरेतरयोगः एव भवति। समग्रस्य पदस्य एकवद्भावः न भवति, अपि तु द्वित्वमेव समग्रस्य पदस्य लभ्यते। अतः इतरेतरयोगत्वात् प्रकृते रथिकाश्वारोहौ इति प्रयोगः लभ्यते। तत्र कथयति अत्र सेनाङ्गत्वेनापि नैकत्वम्। द्वन्द्वश्च प्राणितूरे सेनाङ्गानाम् सेनाङ्गत्वं वर्तते कस्य? रथिकस्य अपि च अश्वारोहस्य। तथापि एकत्वं न भवति। कुतः? यतः अस्य द्वन्द्वस्य याः प्रकृतयः वर्तन्ते ताः प्रकृतयः एकवचनान्ताः वर्तन्ते। पूर्वं पठितैः द्वन्द्वविधायकसूत्रैः तत्रैव द्वन्द्वः कर्तुं शक्यते, यत्र यस्य द्वन्द्वस्य प्रकृतयः बहुवचनान्ताः वर्तन्ते, नान्यत्र। अवगम्यते खलु विषयः? इतोपि अन्यदेकम् उदाहरति। प्लक्षन्यग्रोधौ इति। एवं खलु? तत्र कथं विग्रहः? प्लक्षश्च न्यग्रोधश्च इति। अपि च पूर्वं प्लक्षन्यग्रोधम् इति यदा उदाहरणम् अस्माभिः उदाहृतं पूर्वं मूले प्लक्षन्यग्रोधं प्लक्षन्यग्रोधः इति विकल्पेन खलु तत्र विहितः एकवद्भावः। तत्र तु बहुत्वेन एव अस्माभिः विग्रहः दर्शितः, भवन्तः स्मरेयुः। अतः एव अहं तत्तदुदाहरणसमये वदन्नासं यत् अत्र बहुवचने विग्रहः अस्ति, अत्र किञ्चित् बुद्धिं कुर्वन्तु। मध्ये क्वचित् एकस्य एकवचने अपि विग्रहः उक्तः, तत्रापि सङ्गतिः कर्तव्या। कुतः? कस्य एकवचने विग्रहः उक्तः आसीत् स्मरन्ति? दधि च घृतं च व्यञ्जनवाचकस्य एकवचनम् उक्तम् आसीत्। तत्र किमर्थं बहुत्वं न उक्तं? तत्र कथम् एकवचनत्वेपि एकवद्भावः जातः इति चेत् अस्मिन् वार्तिके व्यञ्जनशब्दस्य अन्तर्भावः नास्ति। फल, सेना, वनस्पति, मृग, शकुनि, क्षुद्र, जन्तु, धान्य, तृण एते एव अत्र पठिताः वर्तन्ते। अतः व्यञ्जनविषये अयं नियमः नान्तर्भवति। समीचीनम्। अतः अत्र प्लक्षन्यग्रोधौ नाम प्लक्षश्च न्यग्रोधश्च इत्येवं तत्र विग्रहः क्रियते। समीचीनम्। अतः अत्र कथयति इह वृक्षद्वन्द्वत्वेपि वृक्षद्वन्द्वः वर्तते खलु? वृक्षद्वन्द्वस्य एकवद्भावव्यवस्था केन उच्यते चेत् यत् सूत्रं वयं पठन्तः एव स्मः, विभाषा वृक्षमृगतृणधान्य इत्यादि सूत्रेण। अतः तेन अत्र एकवद्भावः न भवति। कुतः? यतः अस्य द्वन्द्वस्य याः प्रकृतयः वर्तन्ते ताः प्रकृतयः बहुवचनान्ताः न वर्तन्ते, अपि तु एकवचनान्ताः एव। ते प्रकृतिद्वयम् अत्र वर्तते। ते इमे प्रकृती एकवचनान्ते एव स्तः इति कृत्वा अत्र एकवद्भावः न भवति। यदि बहुवचनान्ता प्रकृतिः स्वीक्रियते अस्माभिः तदा एव तत्र एकवद्भावः भवति। आम्, प्रसङ्गानुसारं क्व बहुवचनान्ता प्रकृतिः ग्राह्या, क्व च एकवचनान्ता प्रकृतिः ग्राह्या इति तु प्रसङ्गानुरोधेन प्रसङ्गं वीक्ष्य अस्माकं विवक्षा प्रसङ्गानुसारं भवति इत्यर्थः। समीचीनम्। कथयति इत्यादि इति मूले उक्तं। तत्र पश्यन्तु पङ्क्तौ किम् उक्तम्? इत्यादि इत्यनेन अन्येषाम् अपि पूर्वं विहितानां
एकवद्भावानां सन्दर्भे अस्माभिः ज्ञातव्यम्। यदि तत्र फलसेना वनस्पति इत्यादीनां यदि अन्तर्भावः भवति तर्हि समीचीनम्। तर्हि फलवाचिनः उदाहरणम् अस्माभिः दृष्टं बदरामलके, सेनावाचकस्य उदाहरणं दृष्टं रथिकाश्वारोहौ वार्तिकक्रमानुसारं, वनस्पति इत्यस्य द्वन्द्वस्य उदाहरणं दृष्टं प्लक्षन्यग्रोधौ इति। यदा वृक्षाः वनस्पतौ अन्तर्भवन्ति इति कृत्वा इत्यादि शब्देन, इत्यादि आदिशब्देन इत्यादि इति शब्दः गृहीतः। तेन वार्तिके अग्रे उक्ताः ये शब्दाः सन्ति मृग शकुनि क्षुद्र जन्तु धान्य तृण इत्यादीनां विषये अपि सः सिद्धान्तः ज्ञातव्यः। कः सिद्धान्तः नाम एतेषां शब्दानां यः द्वन्द्वः वर्तते, सः द्वन्द्वः यदि बहुप्रकृतिः वर्तते, बहुप्रकृतिकः यदि वर्तते तर्हि, अथवा तस्य द्वन्द्वस्य प्रकृतयः यदि बहुवचनान्ताः सन्ति तर्हि एव एकवद्भावः। यदि एकवचनान्तता वर्तते अथवा द्विवचनान्तता वर्तते तदा तु एकवद्भावः न भवति, तदा इतरेतरयोगः एव भविष्यति इत्यर्थः। समीचीनम्। उदाहरति, क्रमशः गच्छति। मूले तानि उदाहरणानि दत्तानि, मूले इत्यादि इत्यनेनैव विषयः समाप्तः। अतः अस्माभिः व्याख्याता अधुना अनुसर्तव्यः। व्याख्याता किं कथयति तत् पश्यन्तु। अग्रिमः अस्ति शब्दः मृगवाचकः, तद्विषये कथयति। रुरुपृषतौ तत्र कथयति अत्र मृगद्वन्द्वत्वेऽपि नैकवत्वम्। कुतः? यतः अत्र विग्रहः कथं स्वीक्रियते? रुरुश्च पृषतश्च। अतः प्रकृते एकवद्भावः न भवति। आम्, यदा तु अस्माभिः बहुत्वेन अत्र बहुवचनत्वम् अत्र स्वीकृतं, यदा अस्य द्वन्द्वस्य प्रकृतयः तत्र अस्य द्वन्द्वस्य पदानि बहुवचनान्तानि यदा स्वीकृतानि तदा तु अस्माभिः अत्र एकवद्भावः अपि कृतः। पश्यन्तु पृष्ठे विभाषा वृक्षमृगतृण इत्यत्र रुरुपृषतम् इत्यपि उदाहृतम्। समीचीनम्। अतः रुरुपृषतौ इति द्वित्वविवक्षायां भविष्यति, बहुत्वविवक्षायां तु रुरुपृषताः इत्यपि भविष्यति। कुतः? विभाषा वृक्षमृग इत्यादिना विकल्पेन एकवद्भावे सति। अपि च द्विवचने अपि द्विवचने प्रयोगः चिन्तनीयः। कथं? रुरुच पृषतौ च इति यदि वदामः तदापि एकवद्भावः न भविष्यति। कुतः? यतः तत्र विद्यमानस्य द्वन्द्वस्य यानि पदानि वर्तन्ते तेषां बहुवचनान्तता नास्ति, परन्तु द्विवचनान्तता वर्तते। अतः रुरुच पृषतौ च इति यदि विग्रहः कृतः, एवमेव पूर्वमपि उदाहरणेषु सर्वत्र एतां बुद्धिं कुर्वन्तु, तादृशः यदि विग्रहः कृतः तदापि तत्र इतरेतरयोगः एव भविष्यति। अतः रुरुच पृषतौ च रुरुपृषताः इत्येव तत्र वक्तव्यं द्विवचनान्ततया। बहुवचनान्ततयाः तु रूपद्वयं भवति, पूर्वं पठितमेव अस्माभिः, रुरुपृषतं रुरुपृषताः इति। समीचीनम्। अग्रे कथयति। अग्रे कः शब्दः वार्तिके वर्तते? इदमुदाहरणं तु मृगविषये। शकुनिविषये पश्यन्तु। शकुनिविषये कथयति हंसचक्रवाकौ कथयति। अत्र शकुनिद्वन्द्वत्वेऽपि नैकवत्वम्। हंसचक्रवाकौ, हंसश्च चक्रवाकश्च एकत्वेन विग्रहः क्रियते, एकवचनान्ततया विग्रहः क्रियते। अतः एकवद्भावः न भवति, अपि तु इतरेतरयोगः एव भवति। यत्र तु बहुवचनान्तेन विग्रहः कृतः अस्माभिः तत्र तु उदाहरणं दृष्टं शुकबकं, शुकबकाः इति। तत्रापि तदपि उदाहरणमत्र स्वीकर्तुं शक्यते। यदि शुकश्च बकश्च इति एकत्वेन उदाहरणं स्वीक्रियते तर्हि शुकबकौ इत्येव यद् मूले उदाहरणं दत्तं, सूत्रस्य मूले यद् उदाहरणं दत्तं। द्विवचनान्ततया स्वीक्रियते तदापि इतरेतरयोगः एव। शुकौ च बकौ च शुकबकाः, एवं खलु? अपि च
बहुवचनान्ततया यदि स्वीक्रियते तर्हि तु पक्षे एकस्मिन् पक्षे एकवद्भावः भविष्यति शुकबकम्, अपरस्मिन् पक्षे शुकबकाः इति बहुवचनान्तता श्रोष्यते। समीचीनम्। तत्र प्रकृते एतेन भिन्नौ पक्षिणौ स्वीकृतौ विषयस्तु स एव। अतः हंसचक्रवाकौ इति भवति। कुतः तत्र हंसश्च चक्रवाकश्चेति एकवचनान्ततया अस्माभिः विग्रहः क्रियते, अतः तत्र एकवद्भावः न भवति इत्यर्थः। अतः एव कथयति किम्, अत्र शकुनिद्वन्द्वत्वे अपि न एकवत्वम्। समीचीनम्। अग्रे कथयति किम्, यूकालिक्षे। पूर्वं यूकालिक्षम् इति पठितं। केन सूत्रेण तत्र अस्माभिः एकवद्भावः क्रियते स्म इति चेत् क्षुद्रजन्तवः इत्यनेन। तत्रापि बहुवचनत्वेनैव अस्माभिः विग्रहः प्रदर्श्यते स्म। कथं यूकाश्च लिक्षाश्च यूकालिक्षम्। परन्तु प्रकृते यूका च लिक्षा च एकवचनत्वेन यदि विग्रहः कृतः, अथवा यूके च लिक्षे च इति द्विवचनान्ततया यदि विग्रहः कृतः, तर्हि क्षुद्रजन्तवः इत्यनेन तत्र विग्रहः न भवति। समीचीनम्। अतः तत्र इतरेतरयोगद्वन्द्वः एव भवति यूकालिक्षे इति। अतः कथयति अत्र क्षुद्रजन्तु द्वन्द्वत्वेऽपि नैकत्वम् इति। समीचीनम्। अग्रिमशब्दः कः अस्ति वार्तिके इत्युक्ते क्षुद्रजन्तोः उदाहरणं दृष्टं धान्यशब्दः वर्तते। धान्यशब्दस्य उदाहरणं ददाति व्रीहियवौ। अत्र विग्रहः कथं, व्रीहिश्च यवश्च। व्रीहियवौ व्रीहिद्वयमस्ति चेत् व्रीहि च यवौ च व्रीहियवाः इति तत्र भविष्यति। यत्र तु बहुवचनान्ततया विग्रहः तत्र तु व्रीहियवं व्रीहियवाः इति विभाषा वृक्षं मृगतृणधान्य इत्यादिना विकल्पेन एकवद्भावे सति। कथयति अत्र धान्यद्वन्द्वत्वेपि नैकवत्वं। प्रकृतेपि धान्यद्वन्द्वे एकवत्वं न भवति, अपि तु इतरेतरयोगत्वात् तत्र द्वित्वमेव श्रूयते इत्यर्थः। समीचीनम्। अन्तिमं शब्दं पश्यन्तु। अन्तिमः शब्दः वर्तते तृण इति शब्दः वार्तिके। तत्र कथयति कुशकाशौ कुशश्च काशश्च। कुशशब्दः तृणवाचकः, काशशब्दोऽपि तृणवाचकः। समीचीनम्। अतः प्रकृतेऽपि एकवचनान्ततया विग्रहः क्रियते इति कृत्वा तत्र एकवद्भावः न भवति। यत्र तु अस्माभिः बहुवचनान्ततया विग्रहः कृतः, कुशाश्च काशाश्च स्मरेयुः भवन्तः अद्यैव अस्मिन्नेव पाठे, तत्र तु विभाषा वृक्षमृगतृणधान्य इत्यादिना सूत्रेण एकस्मिन् पक्षे एकवद्भावः भवत्येव, अपरस्मिन् पक्षे एकवद्भावः न भवति। अतः कुशकाशम् इत्येव तत्र भवति। प्रकृते तु एकवद्भावः न भवति इति कृत्वा कुशकाशौ कुशश्च काशश्च कुशकाशौ कुशौ च काशौ च कुशकाशाः इति एकवद्भाव इतरेतरयोगद्वन्द्वः आश्रीयते वार्तिकनियमवशात्। अतः कथयति अत्र तृणद्वन्द्वत्वेऽपि नैकवत्वम् इत्यर्थः। समीचीनम्। एवञ्च वार्तिकगतानि अपि उदाहरणानि सर्वाणि उक्तानि। वार्तिकस्य च अपि प्रयोजनम् अस्य अस्माभिः स्पष्टीकृतम्। अन्येऽपि विषयाः अस्माकं पूर्वम् एकवद्भावविधायक सूत्रैः ये सम्बद्धाः वर्तन्ते तेऽपि अस्माभिः ज्ञाता। तेषु विषयेषु अपि अस्माभिः कश्चन नियमः ज्ञातः। अतः यदा कदापि वयं प्रयोगोन्मुखाः भविष्यामः, एकवद्भावे विशिष्य द्वन्द्वे एकवद्भाव विषयः यदा अस्माभिः पुरस्क्रियते तदा एतान् नियमान् पुरस्कृत्य एव अस्माभिः तत्र प्रवर्तनीयं भवति, अन्यथा असाधुत्वं प्रसरति। समीचीनम्। अतः अद्य पठितम् एतद् वार्तिकं विभाषा वृक्षमृगतृणधान्य इत्यादि सूत्रस्थञ्च समग्रं विचारं वयं बुद्धौ स्थापयामः। इतोपि एतत् सूत्रगतः विचारः अग्रे प्रवर्त्स्यति। इतोपि अस्मिन् एतत् सूत्रे तत्र
अग्रे सैद्धान्तिकः विचारः अस्माभिः महान् विचारणीयः वर्तते। तत्सर्वम् अस्माभिः आगामिनि पाठे चर्चयिष्यते इति एषः अस्माकम् अद्यतनः पाठः 11 पाठः अत्रैव अद्य अस्माभिः उपसंह्रियते। अतः अत्रैव मङ्गलं कुर्मः। कञ्चन पूर्वपक्षमादाय वयम् अद्यतनविषयं संस्मृत्य पूर्वपक्षं च आदाय श्वस्तनपाठे पुनः उपस्थिताः भविष्यामः। अत्रैव मङ्गलं मुनित्रयं नमस्कृत्य दुदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।